तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अह संवर्तको वह्निरनिलो वधरणीधरः सुप्रसादः प्रसन्नात्मा विश्वभुग्युतुः सत्कर्ता सत्कृतः साधुर्जन्मर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टसृष्टकृच्युतिः सिद्धार्थसिद्धसङ्कल्पः सिद्धिसाधनः वृषभो विष्णुः वृषपर्वाचोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुःखरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपश्चिष्टप्रकाशनः भुवनस्तेजो निधिरः प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रश्चराक्षरोर्भास्करद्युतिः अमृतांशुद्भवो भानुश्चरविदुःसुरेश्वरः औषधं जगदस्येयुः सत्यधर्मपराक्रमः भूतभव्यभवन्नागः पवनः पावनो नरः कामः कामकृत्कान्तः कामः कामप्रभुः युगावैकृत्युगावभतो नैकमायो महाजनः अदृश्यो व्यक्तरूपश्च सहस्रजित अनन्तगित् शिष्टसृष्टेष्वखण्डीनहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपान्निधिरतिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्धस्कन्धधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्वानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौर्यजनेश्वरः अनुकूलः सखावक्तः पत्नीपत्वनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्षिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः हरिर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितञ्जयः विक्षरो रोहितो मार्गो केतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताचरः वृत्पक्षोपणो देवश्रीगर्भः परमेश्वरः कारणं कारणं कर्ता विकर्ता दहनो गृहः व्यवसायो व्यवस्थानः संस्थानस्थानगो ध्रुवः परमे परमः